हरे कृष्णा गीता चैंटिंग प्रकृते क्रियमाणानि गुणैकर्माणि सर्वशः अहंकारविदमूढात्मा कर्ताहमिति मन्यते अत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तिपहृतम् अस्नामि प्रयतात्मनः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्मा ते सङ्गोऽस्त्व कर्मणि सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुच वासांसि जीर्णानि यदा विहाय नवानि गृह्णाति नरोपराणि तदा शरीराणि विहाय जीर्णानि अन्यानि शम्यति नवानि देहि श्रीभगवानुवाच नश्यमे पार्थरूपाणि सदसोऽधसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च यदा यदा हि धर्मस्य ग्राणिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे देशां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगान्तं येन मामुपयान्ति ते व्यवसायात्मिका बुद्धि एकेह गुरुनंदन बहुतकानंदाश्च बुद्धयो व्यवसायिनां तत्विदन्ति प्रणिपातेन परिप्रश्नेन सेवया उपदेशन्ति ते ज्ञानं ज्ञानिनस्तर्वदर्शन भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धि समाधौ न विधीयते अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रित प्राणापानसमायुक्तः पचाम्यन्नं च दुर्विधं बहुनां जननामन्ते ज्ञानवान् मां प्रपद्यन्ते वासुदेव सर्वमिति समाहात्मा स दुर्लभ थैंक यू हरे कृष्णा।